हरि ओम सुवर्णं धर्मं परिवेदवेन इन्द्रस्यात्मानो दशोधाचरन्त अन्तः मनो साचरन्त ब्रह्मान् वो विन्दद्दश भूता रमणे अन्तःप्रविष्टः शास्ताजनानाम् एकसन्बहुधा विचारः शतं शुक्राणि यत्रैकं भवन्ति सर्वे वेदा यत्रैकं भवति सर्वे भूतानि यत्रैकं भवन्ति समानोऽसि न आत्मा जनानाम् अन्तःप्रविष्टस्यास्ताजनानां सर्वात्मा सर्वाः प्रजायत्रैकं भवति चतुर्होतारुयत्र सम्पदं गच्छन्ति देवैः समानोऽसि न आत्मा जनानाम् ब्रह्मेन्द्रमग्निं जगोत्थ प्रतिष्ठाम् दिवो आत्मानं सवितारं बृहस्पति चतुर्होतारं प्रदिशो नुक्लृप्ता वाचो वीर्योत्तपसान्वो विन्दत अन्तःप्रविष्टं कर्तारमेत त्वष्टारं रूपाणि विकुर्वन्तं विपश्चित् अमृतस्य प्राणं यज्ञमिता चतुर्होत्रणामात्मा नं कवो योनिचिक्युः अन्तःप्रविष्टं कर्तारमेत देवानां बन्धुं निहितं गुहासु अमृतेन क्लृप्तं यज्ञमिता चतुर्होत्रणामात्मनं कवो योनिचिक्युः शदान्युतः परिवेद विश्वभारः विश्वमिदं वृणाति इन्द्रस्यात्मा निहितः पञ्चहोता
अमृतं देवानामायुः प्रजानाम् इन्द्रं राजानं सवितारमिता वायुरात्मानं कवयो निचिक्युः रश्मिं रश्मीनां मध्यतपताम् ऋतस्य पदी कवयो निपाति यो आण्डकोषि भुवनं बिभर्ति अनिर्भिर्णः सन्नथ लोकान् विचष्टे यस्यार्धकोशं शुष्मो माहु प्राणमुल्व तेन क्लप्तोऽमृतेनाहमस्मि सुवर्णं कोशं रजोसा परिव्रता देवानां वसुधानीं विराज अमृतस्य पूर्णां तामुकलां विचक्षते पादं पड्डुतुर्नो किला विवित्से ये नर्तव पञ्चधूतक्लप्ताः उतो वा षड्धामनो सूतक्लप्ताः तं षड्भूतारमृतुभिः कल्पमानम् ऋतस्योपदि कवयो निपाति अन्तः प्रोविष्टं कर्तारमेत अन्तश्चन्द्रमसि मनुसाचरन्तम् सहैव सन्तं नो द्विजानन्ति देवाः इन्द्रस्यात्मानं शतो धाचरन्तम् इन्द्रो राजा जगत्तूय ईशे सप्तहोता सप्तधा विक्लप्तः परेणोतुं तन्तु परिप्सिच्यमानम् अन्तरादितिमनो साचरन्ताम् देवानां हृदयं ब्रह्माण्डो विन्दत ब्रह्मैतद्ब्रह्मणो उज्जभारो अर्कंश्च्युत तं शरीरस्य मध्ये आयस्मिन् सप्तपीरवः मिहोतिं बहुलां श्रियम् बभ्रश्वामिन्द्रगोमती अच्युता बहुलां श्रिया सहरिर्वसुवित्तमः
सह ऋर्वसु चेत्तमः पेरुरिद्रायन् पिबन्ते पेरुरिद्रायो पिबन्ते बभ्वश्वामिन्द्रो गोमती अच्युतां बहुलां श्रियां मय्यमिन्द्रो नियच्छतु शतं शता अस्य युक्ता हरिणा अर्वाणाया तु वसुभिरश्मिरिन्द्राः प्रमां होमाळु बहुलां श्रियम् रश्मिरिन्द्रः सविता नियच्छतु घ्रतां तेजो मधु मो घ्रतां तेजो मधु मदिन्द्रिया मय्ययमग्निर्दधातु हरे पतङ्गस्प स हरे पतङ्गः पटधीसु पर्णः दिवीक्षयो नभोसाय इति स न इन्द्रः कामो वरं ददातु पञ्चारं चक्रं परिवर्तते पृथु हिरण्यो ज्योतिः शरीरस्य मध्ये अजस्रं ज्योतिर्नभोसा सर्पदेति स नो इन्द्रः कामो वरं ददातु सप्त युञ्जन्ति रथमिचक्र एको अश्वो वहति सप्तनामा तृणाभिचक्रमजोरमोनं वर्णवर् तृणाभिचक्रमजोरमनर्वा येनैमा विश्वा भुवनानितस्थो भद्रां पश्यतो उपसेदुरग्ने तपो दीक्षामृषयः सुवर्विदाः तदा क्षत्रं बलमुजश्च जातं तदस्मै देवा अभिसन्नमन्तु श्वेतां रश्मिं वो भुज्यमानम् अपां नेतारं भुवनस्य गोपा इन्द्राणिचिक्युपरो मे व्योमन्नो रोहिणी पिङ्गला एकरूपा शरति पिङ्गला एकरूपाः शतं सहस्राणि प्रयुतानि नाव्या नाम अयं यश्वेतो रश्मिः परिसर्वमिदं जगत् प्रजां पशून् धनानि अस्माकं ददातु श्वेतो रश्मिः परिसर्वो बभूव
सुबन्मह्यं पशून् विश्वरूपान् पतङ्गमक्तमसुरस्य मायया हृदा पश्यन्ति मनोसा हृदा पश्यन्ति मनोसा मनीषिणः समुद्रे अन्तः विचक्षते मरीचीनां पदमिच्छन्ति वेधसः पतङ्गुवाचं मनोसा बिभर्ति तां गन्धर्वो वदद्गर्भे अन्तः तां द्यूतमानां स्वर्यो मनीषाम् ऋतस्योपदि कवयो निपान्ति ये ग्राम्या पशवो विश्वरूपाः विरूपाः सन्तु बहुधैकरूपाः अग्निस्ताम् अग्रे प्रमुम्या प्रमुक्तु देवः प्रजापतिप्रजोया संविधानः वीतं स्तुके स्तुके युवमस्मासु नियच्छन्दम् प्रप्रज्ञपतिन्तिरो ये ग्राम्या पशवो विश्वरूपा विरूपाः सन्तु बहुधैकरूपाः तेषां सत्तानामिह रन्तिरस्तु रायस्पोषाय सुप्रजास्त्वाय सुवीर्याय यो आरण्या पशवो विश्वरूपा विरूपा सन्तो बहुधैकरूपाः वायुस्ताम् अग्रे प्रमुक्तु देवाः प्रजापति प्रजोया संविधानः इडायै सप्तं घृतवच्चराचरम् देवा अन्वोविन्दन् गुहाहितो यो आरण्याः पशवो विश्वरूपाः विरूपाः सन्तु बहुधैकरूपाः तेषां सप्तानामिह रन्तिरस्तु रायस्पोषाय सुप्रजास्त्वाय सुवीर्याय हरि ओम तत्सत् ब्रह्मार्पणमस्तु।